ॐ श्री शिवप्रदोष स्तोत्राष्टकम्। ॐ सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बलमशारमवाप्य जन्तोषारोऽयमीश्वर पदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति जान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरादरिद्राः एवै प्रदोष समये परमेश्वरस्य कुर्वन्त्यनन्न मनसोऽङ्घ्रिसरोजपूजां नित्यं प्रविद्य धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तैहैव लोके कैलासशैलभुवने त्रिजगज्जनेत्रीं गौरीं निवेश्य कनकाचिदरत्नपीठे नृत्यं विधातुमविवाञ्छते शूलपाणौ देवः प्रदोष समये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमुखो वेणुं दधत पद्मजस्थालोन्नितकरो रमा भगवती गेयप्रयोगान्वितां विष्णुः सान्द्रमृदङ्गवादन् पटुर्देवा समन्ता स्थिताः सेवन्ते तमनो प्रदोष समये देवं मृडानि पतिम् गन्धर्वयक्षपतगोरगसिद्धसाध्या विद्याधरा मरवराप्सरसां गणाश्च एने त्रिलोकनिलयः सह भूतवर्गः प्राप्ते प्रदोष समये हरिपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्यो धनान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वा जन्मने ब्रह्मणोत्तमः प्रतिग्रहेर्वयो निन्ने नादानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी ददोष परिहारार्थं शरणं यातु शङ्करम्। ॐ सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बलमसारमवाप्य जन्तो सारोऽयमीश्वर पदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरादरिद्राः एवै प्रदोष समये परमेश्वरस्य कुर्वन्तनन्न मनसोऽङ्घ्रिसरोजपूजां नित्यं प्रविद्य धनधान्यकलत्रपुत्र सौभाग्यसम्पदिदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनेत्रीं गौरीं निवेश्य कनकाचिदरत्नपीठे नृत्यं विधातुमविवाञ्छति शूलपाणौ देवः प्रदोष समये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमुखो वेणुं दधत पद्मजस्थालोन्नितकरो रमा भगवती गेयप्रयोगान्वितां विष्णुः सान्द्रमृदङ्गवादन् पटुर्देवः समन्ता स्थिताः सेवन्ते तमनो प्रदोष समये देवं मृडानि पतिं गन्धर्वयक्षपदगोरगसिद्धसाध्या विद्याधरा मरवराप्य सरसां गणाश्च एने त्रिलोकनिलयः सह भूतवर्गः प्राप्ते प्रदोष समये हरिपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्यो धनान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वा जन्मनि ब्रह्मणोत्तमः प्रतिग्रहेर्वयो निन्ने न दानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी ददोष परिहारार्थं शरणं यातु शङ्करम् ॐ सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बलमसारं वाप्य जन्तो सारोऽयमीश्वर पदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरादरिद्राः एवै प्रदोष समये परमेश्वरस्य कुर्वन्तनन्न मनसोऽङ्घ्रिसरोजपूजां नित्यं प्रविद्य धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनेत्रीं गौरीं निवेश्य कनकाचिदरत्नपीठे नृत्यं विधातुमविवाञ्छति शूलपाणौ देवः प्रदोष समये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमुखो वेणुं दधत पद्मजस्थालोन्नितकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादन् पटुर्देवः समन्ता स्थिताः सेवन्ते तमनो प्रदोष समये देवं मृडानि पतिम्
गन्धर्वयक्षपतगोरगसिद्धसाध्या विद्याधरामरवराप्सरसां गणाश्च एने त्रिलोकनिलयः सह भूतवर्गः प्राप्ते प्रदोषसमये हरिपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः तस्मिन् महेशे विदिने जमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वा जन्मनि ब्रह्मणोत्तमः प्रतिग्रहैर्वयो निन्ने नादानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिने ददोष परिहारार्थं शरणं यातु शङ्करम् ॐ सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बलमशारमवाप्य जन्तोषारोऽयमीश्वर पदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति जान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरादरिद्राः एवै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्न मनसोऽङ्घ्रिसरोजपूजां नित्यं प्रविद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तैहैव लोके कैलासशैलभुवने त्रिजगज्जनेत्रीं गौरीं निवेश्य कनकाचिदरत्नपीठे नृत्यं विधातुमभिवाञ्छते शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमुखो वेणुं दधत पद्मजस्थालोन्निधकरो रमा भगवती गेयप्रयोगान्वितां विष्णुः सान्द्रमृदङ्गवादन् पटुर्देवा समन्ता स्थिताः सेवन्ते तमनो प्रदोषसमये देवं मृडानि पतिम् गन्धर्वयक्षपतगोरगसिद्धसाध्या विद्याधरामरवराप्सरसां गणाश्च एने त्रिलोकनिलयः सह भूतवर्गः प्राप्ते प्रदोषसमये हरिपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वा जन्मनि ब्रह्मणोत्तमः प्रतिग्रहैर्वयो निन्ने नादानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी ददोष परिहारार्थं शरणं यातु शङ्करम् ॐ सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बलमसारमवाप्य जन्तो सारोऽयमीश्वर पदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरादरिद्राः एवै प्रदोषसमये परमेश्वरस्य कुर्वन्तनन्न मनसोऽङ्घ्रिसरोजपूजां नित्यं प्रविद्य धनधान्यकलत्रपुत्रा सौभाग्यसम्पदिदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनेत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमविवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमुखो वेणुं दधत पद्मजस्थालोन्निधकरो रमा भगवती गेयप्रयोगान्वितां विष्णुः सान्द्रमृदङ्गवादन् पटुर्देवः समन्ता स्थिताः सेवन्ते तमनो प्रदोषसमये देवं मृडानि पतिं गन्धर्वयक्षपतगोरगसिद्धसाध्या विद्याधरामरवराप्सरसां गणाश्च एने त्रिलोकनिलयः सह भूतवर्गः प्राप्ते प्रदोषसमये हरिपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वा जन्मनि ब्रह्मणोत्तमः प्रतिग्रहैर्वयो निन्ने नादानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिने ददोष परिहारार्थं शरणं यातु शङ्करम् ॐ सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बलमसारं वाप्य जन्तो सारोऽयमीश्वर पदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरादरिद्राः एवै प्रदोषसमये परमेश्वरस्य कुर्वन्तनन्न मनसोऽङ्घ्रिसरोजपूजां नित्यं प्रविद्ध धनधान्यकलत्रपुत्रा सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जने
जनेत्रीं गौरीं निवेशकनकाचितरत्नपीठे नृत्यं विधातुमपि वाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी सतमुखो वेणुं दधत पद्मजस्तालोन्नृतकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादन् पटुर्देवः समन्ता स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानि पतिम् गन्धर्वयक्षपतगोरगसिद्धसाध्या विद्याधरामरवराप्सरसां गणाश्च एने त्रिलोकनिलयः सह भूतवर्गः प्राप्ते प्रदोषसमये हरिपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः तस्मिन् महेशे विदिने जमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वा जन्मनि ब्रह्मणोत्तमः प्रतिग्रहैर्वयो निन्ने नादानाद्यै सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते दुजभाविने परिहारार्थं शरणं यातु शङ्करम् ॐ सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बलमशारमवाप्य जन्तोषारोऽयमीश्वर पदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति जान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरादरिद्राः एवै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्न मनसोऽङ्घ्रिसरोजपूजां नित्यं प्रविद्ध धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तैहैव लोके कैलासशैलभुवने त्रिजगज्जनेत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमपि वाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमुखो वेणुं दधत पद्मजस्तालोन्नृतकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादन् पटुर्देवा समन्ता स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानि पतिम् गन्धर्वयक्षपतगोरगसिद्धसाध्या विद्याधरामरवराप्सरसां गणाश्च एने त्रिलोकनिलयः सह भूतवर्गः प्राप्ते प्रदोषसमये हरिपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वा जन्मनि ब्रह्मणोत्तमः प्रतिग्रहैर्वयो निन्ने नादानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते दुजभामिनी ददोष परिहारार्थं शरणं यातु शङ्करम् ॐ सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बलमसारमवाप्य जन्तोषारोऽयमीश्वर पदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरादरिद्राः एवै प्रदोषसमये परमेश्वरस्य कुर्वन्तनन्न मनसोऽङ्घ्रिसरोजपूजां नित्यं प्रविद्य धनधान्यकलत्रपुत्र सौभाग्यसम्पदिदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनेत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमपि वाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमुखो वेणुं दधत पद्मजस्तालोन्नृतकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादन् पटुर्देवः समन्ता स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानि पतिम् गन्धर्वयक्षपतगोरगसिद्धसाध्या विद्याधरामरवराप्सरसां गणाश्च एने त्रिलोकनिलयः सह भूतवर्गः प्राप्ते प्रदोषसमये हरिपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वा जन्मनि ब्रह्मणोत्तमः प्रतिग्रहैर्वयो निन्ने नादानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी ददोष परिहारार्थं शरणं यातु शङ्करम् ॐ सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बलमसारं वाप्य जन्तोषारोऽयमीश्वर पदाम्बुरुहस्य सेवा
येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत्कथां श्रुतिपुरैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः एवै प्रदोषसमये परमेश्वरस्य कुर्वन्तनन्न मनसो घृसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्रा सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनेत्रीं गौरीं निवेशकनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमुखो भेडुं दधत पद्मजस्तालोन्नृतकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादन् पटुर्देवः समन्ता स्थिताः सेवन्ते तमनो प्रदोषसमये देवं मृडानि पतिम् गन्धर्वयक्षपदगोरगसिद्धसाध्या विद्याधरामरवराप्सरसां गणाश्च एने त्रिलोकनिलयः सह भूतवर्गः प्राप्ते प्रदोषसमये हरिपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः तस्मिन् महेशे विदिने जमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वात् जन्मनि ब्रह्मणोत्तमः प्रतिग्रहैर्वयो निन्ने नादानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते दुजभामिने दोषपरिहारार्थं शरणं यातु शङ्करम् ॐ सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बलमशारमवाप्य जन्तोषारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति जान्ये एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः एवै प्रदोषसमये परमेश्वरस्य कुर्वन्तनन्न मनसो घृसरोजपूजां नित्यं प्रविद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनेत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमुखो वेणुं दधत पद्मजस्तालोन्नृतकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादन् पटुर्देवा समन्ता स्थिताः सेवन्ते तमनो प्रदोषसमये देवं मृडानि पतिम् गन्धर्वयक्षपदगोरगसिद्धसाध्या विद्याधरामरवराप्सरसां गणाश्च एने त्रिलोकनिलयः सह भूतवर्गः प्राप्ते प्रदोषसमये हरिपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वात् जन्मनि ब्रह्मणोत्तमः प्रतिग्रहैर्वयो निन्ने नादानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते दुजभामिनी ददोषपरिहारार्थं शरणं यातु शङ्करम् ॐ सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बलमसारमवाप्य जन्तोषारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः एवै प्रदोषसमये परमेश्वरस्य कुर्वन्तनन्न मनसो घृसरोजपूजां नित्यं प्रविद्धधनधान्यकलत्रपुत्रा सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनेत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमुखो वेणुं दधत पद्मजस्तालोन्नृतकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादन् पटुर्देवः समन्ता स्थिताः सेवन्ते तमनो प्रदोषसमये देवं मृडानि पतिम् गन्धर्वयक्षपदगोरगसिद्धसाध्या विद्याधरामरवराप्सरसां गणाश्च एने त्रिलोकनिलयः सह भूतवर्गः प्राप्ते प्रदोषसमये हरिपार्श्व
हरिपार्श्वसंस्था अतः प्रदोषे शिव एक एव पूज्यो धनान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिने यजमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष देतनिः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिग्रहैर्वयो निन्ने न दानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्त्येदुजभामिनी ददोष परिहारार्थं शरणं यातु शङ्करम् ॐ सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि उपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारं वाप्यजन्तो सारोऽयमीश्वर पदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणवन्ति चान्ये एतत्कथां श्रुतिपुरैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः एवै प्रदोषसमये परमेश्वरस्य कुर्वन्ति नन्न मनसो घृसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्रा सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनेत्रीं गौरीं निवेशकनकाचितरत्नपीठे नृत्यं विधातुमपि वाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमुखो भेडुं दधत पद्मजस्तालोन्नृतकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादन् पटुर्देवः समन्ता स्थिताः सेवन्ते तमनो प्रदोषसमये देवं मृडानि पतिम् गन्धर्वयक्षपदगोरगसिद्धसाध्या विद्याधरामरवराप्सरसां गणाश्च एन्ने त्रिलोकनिलयः सह भूतवर्गः प्राप्ते प्रदोषसमये हरिपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्यो धनान्ये हरिपद्मजाद्यः तस्मिन् महेशे विधिने यजमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष देतनिः पूर्वा जन्मनि ब्रह्मणोत्तमः प्रतिग्रहैर्वयो निन्ने नादानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्तेदुजभामिनी ददो परिहारार्थं शरणं यातु शङ्करम् ॐ इति स्त्री स्कन्दोक्तं शिवप्रदोषस्तोत्राष्टकं सम्पूर्णम् ॐ श्री शिवाय नमः।